नमः कणादगौतमादिभ्यस्तर्कविद्यासम्प्रदायकर्तृभ्यो ऋषिभ्यो महद्भ्यो गुरुभ्यः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। पूर्वस्मिन् पाठे किं सम्पन्नम् इति विषयं दृष्ट्वा अद्यतन विषयं प्रविशामः। पाठारम्भे के विषयाः पाठ्ये निरूप्यन्ते इति विषयः उक्तः। ततः परं शब्दप्रमाणं नाम किम् इति प्रश्नं कृत्वा तत्र प्रथमतया प्रमाणस्य स्वरूपं चिन्तितम्। प्रमीयते अनेन इति प्रमाणम्, येन प्रमात्मकं ज्ञानम् उत्पद्यते तत् प्रमाणम् इति कथ्यते। एवञ्च शाब्दबोधः प्रमा, शब्दज्ञानं प्रमाणम्, अनयोः कार्यकारणभावः अस्ति इति अस्माभिर्दृष्टम्। किं शब्दप्रमाणं नाम आप्तोच्चरितत्वे सति वाक्यत्वं प्रमाणीभूतशब्दस्य लक्षणम्। तर्हि शब्दप्रमाणस्य लक्षणं दृष्टम्। तर्हि शब्दप्रमाणं नाम किम् इति चेत् आप्तेन उच्चरितं वाक्यम् एव शब्दप्रमाणपदेन कथयितुं शक्यते। को नाम आप्तः इत्युक्ते यथार्थवक्ता एव आप्तः इति पदेन कथ्यते प्रकृते। एवञ्च प्रयोगहेतुभूत यथार्थज्ञानवान् यः स एव भवति आप्तः। तर्हि आप्तो नाम कः इति अस्माभिर्दृष्टम्। ततः परम् आप्तोच्चरितत्वे सति वाक्यत्वम् इत्यस्ति। वाक्यस्य लक्षणं द्रष्टव्यम्। किन्नाम वाक्यम्? पदानां समुदायः वाक्यं, वाक्यन्नाम पदसमूहः। प्रसिद्धमेव इदं। वाक्यन्नाम पदसमूहः इदं तु प्रसिद्धम्। परन्तु अत्र विशेषः कः? अत्र कुत्रापि अस्माकं संशयः न भवति। पदन्नाम किम् इत्यत्रैव संशयः। संशयः इत्युक्ते इदं विशेषेण ज्ञातव्यम् इति आशयः। तर्हि किन्नाम पदम् इति चेत् एतदर्थं नैयायिकाः वदन्ति शक्तं पदम्, शक्तत्वं पदस्य लक्षणम् इति आशयः। पश्यामः कथं शक्तत्वम् इत्यादिकं वक्तुं शक्यते इति क्रमेण अग्रे ज्ञातुं शक्यते। तर्हि मतभेदेन पदस्वरूपं ज्ञातव्यम् इति कृत्वा वैयाकरणानां मते पदन्नाम किं, नैयायिकानां मते पदन्नाम किम् इत्यस्माभिर्दृष्टम्। वैयाकरणानां मते सुप्तिगन्तं पदम् इत्युच्यते। इत्युक्ते प्रकृतिप्रत्ययसमुदायस्यैव पदत्वम्। नैयायिकानां मते तु तथा नास्ति। शक्तमेव पदम् इति नैयायिकानां पक्षः। शक्तस्यैव पदत्वं नैयायिकैः अङ्गीक्रियते। कथं शक्तत्वं नाम किं? शक्तिनिरूपकत्वम्। अस्य अभिप्रायस्तु अद्यतनपाठे ज्ञातुं शक्यते, तदुपपादयिष्यामि। तर्हि आहत्य नैयायिकमते इदं ज्ञातव्यम्। शक्तम् एव पदम् इत्युच्यते। अतः प्रातिपदिकस्य, केवल प्रातिपदिकस्यापि पदत्वं वक्तुं शक्यते, प्रत्ययस्यापि पृथक् रूपेण पदत्वं वक्तुं शक्यते। कदाचित् अद्य ग्रूप् मध्ये चर्चा आसीत्। किं विकरणप्रत्ययसहितस्यैव वक्तव्यं वा इत्यादिकं तथा आग्रहो नास्ति। इदानीम् उदाहरणार्थं गमलृगतौ इति धातुः, तत्र गम धातुः इति वर्तते। गम धातोः
गमनम् अर्थः एवं वदामः। तर्हि धातोः अर्थः उच्यते। घट इत्यस्य घटः इत्यर्थः लभ्यते वा? तर्हि तत्र कश्चित् प्रत्ययः योज्यते चेत् किं भवति? वाक्यं सम्पन्नं वा इत्युक्ते यदि युज्यमानस्य तस्य प्रत्ययस्य पृथक् अर्थः वर्तते तर्हि पदत्वं वदामः। केवलं घट इत्यनेन कोऽपि अर्थः उपस्थितो न भवति। अतः घट इत्यस्य पदत्वं सन्दिग्धमेव, चिन्तनीयं न भवति प्रायः। परन्तु धात्वादिस्थलेषु एवं वक्तुं शक्यते, गम इत्यस्य गमनम् इत्यर्थः, गमनरूप अर्थे शक्तिः अस्ति गम इत्यस्य, तस्मात् गम इत्यपि एकं पदं वक्तुं शक्यते। करणप्रत्ययसहितस्यैव इति वक्तव्यं नास्ति। अत्रापि रक्षति इत्यत्रापि रक्ष इति धातुः इति चेत् रक्ष इत्यस्य रक्षणम् अर्थः, तर्हि रक्ष इति एकं पदं तथा वक्तुं शक्यते। एवं रूपेण नैयायिकानां मते पदस्वरूपम् एवं भवति इति चिन्त्यते। तर्हि पदस्वरूपं ज्ञातं चेत् वाक्यस्वरूपं तत्क्रमेणैव भवति। तार्किकमते शक्तं पदम् इत्युक्तम् इति कृत्वा शक्तपदसमूहः एव वाक्यं भवति, घटम् इति एकं वाक्यं। वैयाकरणास्तु परस्परान्वयी भावापन्न क्रियाकारकवाचकपदसमुदायः, क्रियावाचकपदम् अपेक्षितं, कारकवाचकं पदम् अपेक्षितं, तादृशपदसमुदायस्यैव वाक्यत्वं वदन्ति। अतः रामः गच्छति इति वाक्यम् आहत्य शब्दप्रमाणं पुनः अयमपि अंशः चिन्तितः। पदसमूहमात्रस्य वाक्यत्वेन क्रियापदसमभिव्याहारनियमः नास्ति। अतः नीलो घटः इत्यत्र क्रियापदविरहस्थलेपि वाक्यत्वं नैयायिकानां सम्मतं, वैयाकरणैस्तु तत्र पुनः क्रियाध्याहारः वक्तव्यः, तदानीमेव वाक्यत्वं सम्पद्यते इति वैयाकरणैः उच्यते। तर्हि हन्ततो गत्वा प्रमाणस्य स्वरूपम् उपपादितम्। आप्तो चरितं वाक्यम् एव प्रमाणीभूतः शब्दः, शाब्दबोधं प्रति पदज्ञानम् एव करणं भवति इति पर्यन्तं चिन्तनं कृत्वा स्थापितम्। इदानीं किञ्चित् अग्रे गच्छामः। शाब्दबोधं प्रति पदज्ञानं करणम् इत्युक्तं। पदं करणम् इति नोच्यते। किमर्थं? केवलस्य पदस्य शाब्दबोधं प्रति करणत्वम् अस्ति वा इत्युक्ते केवलस्य पदस्य करणत्वं नास्ति, परन्तु पदज्ञानस्यैव। कथं? किञ्चिदेकं विषयम् उपपादयामि, सर्वेपि सावधानतया शृण्वन्तु। एकः पुरुषः चेष्टया किञ्चित् वदति, कदाचित् एवं चेष्टा नाम एतादृश शरीराभिनयः इति वक्तुं शक्यते। एवं करोति, तस्य आगच्छतु इति अर्थः खलु। एवं करोति, आगच्छतु इति तस्य अर्थः। एवं करोति इति एवं भिन्न भिन्न अभिनयपुरस्सरम् अपि किञ्चित् वक्तुम् इच्छति कश्चित्। तर्हि तत् शृण्मश्चेत् अस्माभिः किं तेन उक्तम् इति अवगन्तुं शक्यते। तेन किम् उक्तम् इति अस्माभिः अवगन्तुं शक्यते। तस्मात् केवलं पदं शाब्दबोधं प्रति कारणम् अथवा करणम् इत्यदि उच्यते, तस्मिन् स्थले पदमेव नास्ति इति कृत्वा पदाभावेपि शाब्दबोधस्तु जायते। तर्हि कारणाभावेपि कार्यम् उत्पन्नम् इति कृत्वा अन्वयव्यभिचारः व्यतिरेकव्यभिचारदोषः स्यात्। बोद्भीदं पदं श्रुतं स्यात्, व्यतिरेकव्यभिचारः। व्यतिरेकव्यभिचारः नाम यत्र कारणं नास्ति चेदपि कार्यम् उत्पन्नं, कारणाभावेपि कार्यस्य उत्पत्तिः यत्र तत्र व्यतिरेकव्यभिचारः इति उच्यते। अस्माभिः मङ्गलवादे विषयः पठितः तर्कसिद्धान्तसङ्ग्रहपाठे। एवञ्च कारणाभावेपि कार्यम् उत्पन्नम् इति कृत्वा व्यतिरेकव्यभिचारः। कथं? पश्यन्तु, शाब्दबोधः इति कार्यं पदं करणं, पदम् अथवा शब्दः करणम् इति यदि उच्यते तर्हि व्यतिरेकव्यभिचारः इति। व्यतिरेकव्यभिचारस्तु कार्यकारणभावे आपाद्यते। कार्यं किं? शाब्दबोधः। करणं किमित्युच्यते? यदि पदं करणम् इत्युच्यते, स्वरूपतः पदस्य यदि करणत्वं, तर्हि व्यतिरेकव्यभिचारः भवति। कथं व्यतिरेकव्यभिचारः? इदमिदानीं मया इदम् उपपादितम्।
कथम् इत्युक्ते कारणस्य अभावे अपि यदि कार्यम् उत्पन्नं तर्हि व्यतिरेक व्यभिचारः। व्यतिरेक व्यभिचारः सम्पन्नश्चेत् तयोः पदार्थयोः कार्यकारणभावः वक्तुं न शक्यते। प्रकृते कश्चित् पुरुषः शब्दोच्चारणं न करोति, शब्दोच्चारणं विना केवलं चेष्टां करोति, तर्हि सः यदि चेष्टां करोति तर्हि दूरे अथवा तत्पुरतः वर्तमानस्य पुरुषस्य कृते बोधस्तु भवति। तेन किम् उक्तम् इति शाब्दबोधस्तु भवति। हस्तम् एवं कृत्वा एवं करोति, एवं कृत्वा एवं करोति, तस्य अर्थः भवान् आगच्छतु। एवं प्रदर्श्य एवं करोति, भवान् आगच्छतु इति अयम् अवगच्छति। भवान् आगच्छतु इति तेन उक्तम् इति अनेन अवगतं चेत् शाब्दबोधः सम्पन्नः इत्यर्थः। तस्मादेव सः तस्य निकटं प्रवर्तते। पश्यन्तु, शाब्दबोधः जातः, परन्तु तत्र पदं नास्ति। स्वरूपतः पदं तु नास्ति, तत्र पदं तत्र भवेत्, तेन उक्तं चेत् स्वरूपतः पदं तत्र अस्ति इत्याशयः। तेन पदमेव नोक्तं, केवलं चेष्टा प्रदर्शिता चेत् स्वरूपतः पदं तत्र नास्ति इत्याशयः। पदस्वरूपं तत्र नास्ति। उच्चरितं पदं तत्र अस्ति चेत् अथवा अनेन श्रुतं चेत् स्वरूपतः पदं तत्र अस्ति इत्याशयः। तेन पदमेव नोक्तम् इति कृत्वा किं सम्पन्नं, स्वरूपतः पदं तत्र न श्रुतं, नास्ति। तर्हि पदस्य अभावेपि कार्यम् उत्पन्नम् इति कृत्वा व्यतिरेकव्यभिचारः सम्पन्नः। प्रायः व्यतिरेकव्यभिचारः सर्वैः अवगतः इति मन्ये। तत्परिहारार्थं किं कर्तव्यं, पदं करणमिति न वक्तव्यं, पदज्ञानं करणम् इति वक्तव्यं। पदज्ञानं करणम् इति यदा उच्यते तदानीं पूर्वोक्तदोषः नास्ति। कथं पूर्वोक्तदोषः नास्ति? पश्यन्तु, प्राक् कारणस्य अभावे अपि कार्यम् उत्पन्नम् इति स्थितिः आसीत्, परन्तु इदानीं पदज्ञानं करणम् इति यदा उच्यते पूर्वतनदोषः न भवति। कथं? सः यदा चेष्टां करोति, एवं कृत्वा एवं करोति, तर्हि भवान् आगच्छतु इत्यर्थः खलु। तर्हि भवान् आगच्छतु इति पदम् अनेन ज्ञायते। पदज्ञानं तु सम्पन्नं। पदं कथं ज्ञातम्? अनुमानेन ज्ञातम्। एतादृशी चेष्टा, एतादृश पदद्योतकम् इति किञ्चित् केनचित् प्रकारेण अनुमानं कृत्वा तादृशं पदज्ञानम् अयं प्राप्तवान्। अनुमानेनैव तत्र वक्तव्यं भवति। तर्हि तादृशचेष्टां दृष्ट्वा एतादृशी चेष्टा एतादृश पदं द्योतयति इति सः अनुमानं करोति, तदानीं तस्य कृते पदज्ञानं प्राप्तं। पदज्ञानेन अग्रे तस्य कृते शाब्दबोधः। प्रथम पदज्ञानं कथं जातं? भवान् आगच्छतु, भवान् इति पदम्, आगच्छतु इति पदं च तेन वक्तुम् इष्टम् इति सः ज्ञातवान्। तर्हि पदज्ञानं प्राप्तम्, अतः पदज्ञानेन अग्रे शाब्दबोधः सम्पन्नः। एवञ्च यत्र चेष्टया शाब्दबोधः सम्पन्नः तत्र पदं नास्ति चेदपि पदज्ञानं तु वर्तते इति कृत्वा पदज्ञानेनैव शाब्दबोधः सम्पन्नः। एवञ्च पदज्ञानं करणम् इति यदि उच्यते तर्हि करणं तु अस्ति अथवा कारणं तु अस्ति, पदज्ञानं तु अस्ति। पदज्ञानं कथं प्राप्तं? तस्य चेष्टां दृष्ट्वा अनेन अनुमितं, पदज्ञानम् अनुमितं। तर्हि पदज्ञानेन शाब्दबोधः जातः, तर्हि कारणमस्ति, अतः कार्यमुत्पन्नं। तस्मात् व्यतिरेकव्यभिचारदोषपरिहारार्थं पदं करणमिति न वक्तव्यं, पदज्ञानं करणमिति वक्तव्यम् इति विशेषः। अतः शाब्दबोधः इति प्रमा, पदज्ञानम् एव करणम् इति वक्तव्यम्। अत्र पदम् इत्यनेन एकं पदमित्याशयो न, तत्र आप्तोच्चरितं वाक्यं प्रकृते पदपदेन विवक्षितं। तत्र प्रमाणीभूतः शब्दः इत्युक्ते मया पदमित्युक्तं शब्दज्ञानं करणमित्युच्यते। अत्र शब्दपदेन किं विवक्षितम्? आप्तोच्चरितं वाक्यं प्रकृते शब्दपदेन विवक्षितम्। अत्र स्लैड् मध्येपि यदा भवद्भ्यः प्रेष्यते तदानीम् अत्र पद शब्दज्ञानमित्येव लिखित्वा प्रेषयामि। अत्र मया अधुना तु पदज्ञानमिति लिखितं, तत् श्रुत्वा कदाचित् कन्फ्यूजन् भवेत् अस्माकम्। अतः शब्दप्रमाणं, शब्दज्ञानं करणमिति वदामः। तर्हि शब्दः तेन अनुमितः, शब्दस्य अनुमानेन शब्दज्ञानं प्राप्तवान्,
शब्दज्ञानेन शाब्दबोधः सम्पन्नः। तस्मात् शब्दः करणम् इति न वक्तव्यं, शब्दज्ञानं करणम् इति वक्तव्यम् इति आशयः। शब्दः नाम प्रकृते आप्तोच्चरितं वाक्यमेव प्रमाणीभूतः शब्दः। तज्ज्ञानं शाब्दबोधं प्रति करणम् इति वक्तव्यम् इति आशयः। अत्र अहं स्लैड् मध्ये यदा भवद्भ्यः प्रेष्यते शब्दज्ञानमिति लिखामि, इत्युक्ते शब्दः पदं समानं तथापि शब्द इति शब्दः प्रयुक्तः वर्तते इति कृत्वा शब्दज्ञानमित्येव वयं वदामः, तदानीं स्पष्टता भवति, तत्र संशयादिकं न इति तद्विषये। अतः एव उच्यते शब्दज्ञानं करणम् इत्युक्तं खलु। इदञ्च शब्दज्ञानं कीदृशं द्विविधं भवति, कदाचित् प्रत्यक्षात्मकं कदाचित् स्मरणात्मकं चेत्। प्रत्यक्षात्मकमपि भवितुमर्हति, स्मरणात्मकं भवितुमर्हति। इदानीं कश्चन वदति मम कृते, तदानीं तत् शब्दज्ञानं कीदृशं सम्पन्नं, प्रत्यक्षात्मकम्। इदानीं सः वदति, श्रावणं प्रत्यक्षं मम जातम्। इदानीम् अहं वदन् अस्मि, भवन्तः शृण्वन्तः सन्ति, तर्हि भवद्भ्यः शब्दज्ञानं यज्जायमानं तत् प्रत्यक्षात्मकं शब्दज्ञानं। कश्चन चेष्टां दृष्ट्वा शब्दम् अनुमिनोति, तत्स्थले प्रत्यक्षात्मकं नास्ति, कदाचित् अनुमित्यात्मकं वा सम्पन्नम्। अथवा कदाचित् किं स्मरणात्मकं शब्दज्ञानं भवितुमर्हति। तेन ह्यः उक्तम् एवमासीत् खलु इति, तेन उक्तं पदं किम् इति अहम् इदानीं स्मरामि। तर्हि पदं श्रुत्वा ओ अयमर्थो वा, कदाचित् अस्माभिः वाक्यं श्रुतं भवति, अस्तु एतद् वाक्यं वास्तु अनन्तरम् अहं चिन्तयामि इति उक्त्वा गच्छामः। इदानीम् अस्माकं पाठशालायाम् एवं भवति स्म, आचार्यैः किञ्चित् वाक्यम् उच्यते, अस्माभिः तत्काले नावगतम् इति भवति स्म। तर्हि तैः उक्तं वाक्यं मनसि धृत्वा वयम् अग्रे गच्छामः। सः पाठिना सह उपविश्य बहु आचार्यैः एवम् उक्तमासीत् पाठकाले, कः अर्थः अस्य वाक्यस्य इति वाक्यं स्मरामः। किञ्चित् विचार्यमाणे ओ अयमभिप्रायो वा इति शाब्दबोधः जातः। अथवा कश्चित् शब्दः कस्यचित् सकाशात् श्रुतः, अथवा कश्चित् श्लोकः श्रुतः, तर्हि तत् श्लोकं श्रुत्वा तत्काले नावगतम् अस्माभिः, श्लोकं श्रुत्वा गच्छामः। गमनानन्तरं विचार्यमाणे एकैकस्य पदस्य कः अर्थः इति विचार्यमाणे तत्र शाब्दबोधः सम्पन्नः। तत्र सर्वत्रापि शब्दज्ञानात्, स्मरणात्मकशब्दज्ञानात् शाब्दबोधः जातः। तर्हि शब्दज्ञानम् इति यत् प्रमाणीभूतं शब्दज्ञानमस्ति, तत् शब्दज्ञानं प्रत्यक्षात्मकं भवति, स्मरणात्मकं भवति, अनुमित्यात्मकं भवति। तेन प्रकारेण कथञ्चित् ज्ञानं भवेत्, न केवलं शब्दः, शब्दज्ञानम् इत्यत्र अस्माकं तात्पर्यम्। तत्र शब्दज्ञानं प्रत्यक्षाद्यात्मकम्, आदिपदमपि योजनीयं, प्रत्यक्षाद्यात्मकं स्मरणात्मकं चेति इति अस्ति। द्विविधमपि करणं भवति, प्रत्यक्षाद्यात्मकमपि भवति इत्युक्ते अनुभवात्मकमपि भवितुमर्हति, स्मरणात्मकमपि भवितुमर्हति इत्यत्र तात्पर्यम्। तादृशं शब्दज्ञानम् एव शब्दप्रमाणम् इति पदेन उच्यते इति विशेषः। तर्हि प्रमाणं ज्ञातम्। एतावता प्रमाणविचारः पूर्णतया समाप्तः। शब्दज्ञानं नाम किमिति अस्माकं कृते स्पष्टतया ज्ञातम्। पुनः तद् ज्ञातव्यं नास्ति। इतः परम् अग्रे गच्छामः। शब्दज्ञानं प्रमाणम् इति चेत् पदार्थोपस्थितिः व्यापारः इत्युच्यते। पदार्थोपस्थितिः व्यापारः इत्यत्र केवलं पदार्थोपस्थितिः व्यापारः इति न उच्यते, पदजन्यपदार्थोपस्थितिः व्यापारः इत्युच्यते। केवलं पदजन्यपदार्थोपस्थितिः व्यापारः इति नोच्यते, वृत्तिज्ञानसहकृतपदजन्यपदार्थोपस्थितिः व्यापारः इति उच्यते। तर्हि वृत्तिज्ञानसहकृतपदजन्यपदार्थोपस्थितिः व्यापारः। का नाम वृत्तिः, वृत्तिः नाम का इति ज्ञातव्यम्। इदानीं वृत्तेः विषये अवगच्छामः। वृत्तिः द्विविधा भवति, शक्तिवृत्तिः, लक्षणावृत्तिः इति वृत्तौ द्वैविध्यं वर्तते। वृत्तिः नाम का, पदस्य अर्थस्य च मध्ये वर्तमानः सम्बन्धः वृत्तिः इति पदेन कथ्यते। पदस्य अर्थस्य च मध्ये वर्तमानः सम्बन्धः। इदानीं घट, एकः घटः वर्तते, घटस्य उपरि कश्चन पटः स्थापितः, तर्हि तादृशपटस्य घटस्य च मध्ये कश्चन सम्बन्धः अस्ति खलु। कः सम्बन्धः, संयोगाख्यः सम्बन्धः। इदं तु ज्ञायते, द्वयोः द्रव्ययोर्मध्ये संयोगः, तत्र संयोगात्मकः सम्बन्धः वर्तते।
एवमेव यथा तत्र एवं भिन्न भिन्न स्थलेषु भिन्न भिन्न सम्बन्धाः वर्तन्ते, यथा तत्र तथा सम्बन्धः वर्तते तद्वत् पदस्य अर्थस्य च मध्येपि कश्चन सम्बन्धः वर्तते। तस्यैव सम्बन्धस्य वृत्तिः इति नाम। पदार्थयोः मध्ये वर्तमानः सम्बन्धः वृत्तिः। अर्थः कः? इदानीं घट इति एकं पदम्, घट इति एकं पदम्। घटपदस्य अर्थः अन्यः अस्ति। पुरतः वर्तमानं यत् कम्बुग्रीवादिवत् स्वरूप आकृतिः या वर्तते, सः अर्थः। मृण्मयपात्रं घटपदेन उच्यते खलु। पुरतः वर्तमान मृण्मयपात्रं यत् तत् घटपदस्य अर्थः। घट इत्युक्ते घकारोत्तर अकारोत्तर टकारोत्तर अकारोत्तर विसर्गः घट शब्दः। एवं वा? घट पदं तादृशं। तस्ययो अर्थः, अर्थः कः? मृण्मयपात्रं। तर्हि घकारोत्तर अकारोत्तर टकारोत्तर अकारोत्तर विसर्गात्मकं यत् घट इति पदमस्ति, तस्य अनन्तरं मृण्मय पात्रं यद्वर्तते पुरतः, सः अर्थः। तस्य च मध्ये वर्तमानः यः सम्बन्धः तस्यैव वृत्तिः इति नाम। एवञ्च पद अर्थयोः मध्ये वर्तमानः सम्बन्धः वृत्ति इति पदेन कथ्यते। एवं सर्वत्रापि अस्माभिः ज्ञेयम्। इदानीं मम नाम सत्यनारायणः। सत्यनारायण इति पदं, तेन पदेन इदं शरीरम् उच्यते। तर्हि एतत् शरीरम् अर्थः। तस्य पदस्य अस्य अर्थस्य च मध्ये वर्तमानः यः सम्बन्धः वृत्तिः इति तस्य कृते कथ्यते। एवञ्च सर्वत्रापि पद अर्थयोः मध्ये वर्तमानः सम्बन्धः वृत्तिः इति पदेन कथ्यते। तर्हि पद अर्थयोः मध्ये वर्तमानः सम्बन्धः द्विविधः: शक्तिरूपः सम्बन्धः, लक्षणारूपः सम्बन्धश्च। उभयोः विषयेपि अस्माभिः इदानीं ज्ञातव्यमस्ति। तत्र प्रथमः सम्बन्धः शक्तिः, अत्यन्तं मुख्यं भवति। शक्तिः नाम का? ईश्वरस्य इच्छा एव शक्तिः इति पदेन कथ्यते। ईश्वरस्य इच्छा एव शक्तिः। पद अर्थयोः मध्ये वर्तमानः सम्बन्धः शक्तिः इति उच्यते। इदानीम् एकः अयं सम्बन्धः, पदार्थयोः मध्ये वर्तमानः सम्बन्धः शक्त्याख्यः, शक्तिवृत्तिः विषये इदानीं चिन्तयामः। अन्यः अपि अर्थः अस्ति, तदेव अत्र इदानीं पश्यन्तु। पदं ग्रामपदं वर्तते। ग्राम, ग आ ऋ म आ, ग्राम, ग्रामः विसर्गः। ग ऋ आ, ग्रा, ग ऋ आ म आ विसर्गः, ग्रामः इति पदमस्ति। पुरतः ग्रामः इति कश्चन अर्थः वर्तते। अनयोः मध्ये वर्तमानः यः सम्बन्धः सः शक्तिः इति उच्यते। तदेव अत्र चित्ररूपेण प्रदर्शितम्। पश्यन्तु, ग्रामपदेन अयम् अर्थः बोद्धव्यः इति ईश्वरस्य इच्छा। ईश्वरस्य इच्छा एव शक्तिः। ग्रामपदेन अयमेव अर्थः बोद्धव्यः, नान्यः इति ईश्वरस्य इच्छा। तादृश ईश्वरस्य इच्छा एव शक्तिः इति पदेन कथ्यते। अत्र प्रश्नः भवति, कथं ज्ञायते? ग्रामपदेन अयमेव अर्थः बोद्धव्यः इति ईश्वरस्य इच्छा वर्तते इति मया कथं ज्ञायते? ईश्वरस्तु मम निकटे आगत्य नोक्तवान्, भोः ग्रामपदेन अयमर्थः भवता ज्ञातव्यः इति ईश्वरस्तु आगत्य नोक्तवान्। तर्हि कथं मया ज्ञायते ईश्वरपदेन अयमर्थः बोद्धव्यः इति चेत् तदर्थमेव शक्तिग्राहक उपायाः इति अस्माभिरुक्तम्। शक्तिग्रहोपायाः इति अस्माभिः कुत्र इदं पठितमस्ति। तत्र बहुविध शक्तिग्रहोपायाः वर्तन्ते। के व्याकरणात् शक्तिग्रहो भवति, उपमान प्रमाणात् शक्तिग्रहो भवति, व्याकरणोपमान कोशाप्तवाक्यात् कोशेनापि शक्तिग्रहो भवति, आप्तवाक्यात् शक्तिग्रहः भवति। इत्युक्ते शक्तिः ज्ञायते इति। पदस्य कस्मिन् अर्थे शक्तिः अस्ति इति कथं ज्ञायते? व्याकरणात् ज्ञायते। तत्र प्रत्ययानां
कः अर्थः इति व्याकरणात् ज्ञायते। येषां कस्य कस्य प्रत्ययस्य कः कः अर्थः इत्यादिकं सर्वं व्याकरणात्, धातोः कः अर्थः तत्सर्वं व्याकरणात् ज्ञायते। अनन्तरं व्याकरणकोशः, बहूनां प्रातिपदिकानां कः अर्थः इत्यादिकं सर्वं कोशात् ज्ञायते। एवं वा आप्तवाक्यादपि ज्ञायते पदस्य कः अर्थः। व्यवहारतः अपि ज्ञायते, वृद्धव्यवहारेण वाक्यशेषात् ज्ञायते। इत्येवं बहुविध शक्तिग्रहोपायाः वर्तन्ते। शक्तिग्रहश्च व्याकरणोपमानकोशाप्तवाक्याद् व्यवहारतश्च वाक्यस्य शेषात् विवृतेर्वदन्ति सान्निध्यतस्सिद्धपदस्य वृद्धाः इति बहवः शक्तिग्रहोपायाः प्रदर्शिताः। तादृशैः उपायैः पदस्य कस्मिन् अर्थे शक्तिः वर्तते इति ज्ञातुं शक्यते। पदस्य कस्मिन् अर्थे शक्तिः नाम अस्य पदस्य अनेन पदेन कः अर्थः बोद्धव्यः इति ईश्वरस्य इच्छा वर्तते इति तु एतादृशैः बहुभिः प्रकारैः अस्माभिः ज्ञातुं शक्यते। एवञ्च पदस्य अर्थस्य मध्ये वर्तमानः सम्बन्धः शक्तिः, सा शक्तिः एवं बहुविधैः उपायैः ज्ञातुं शक्यते इति अस्माभिः पठितम्। तदेव अत्र उपपादितं तावदेव। ग्रामपदात् ग्रामः बोद्धव्यः अर्थात् ज्ञातव्यः इति ईश्वरस्य इच्छायाः आकारः। किं ग्रामपदात् ग्रामः बोद्धव्यः इति ईश्वरस्य इच्छायाः आकारः। तर्हि ग्रामपदस्य ग्रामात्मक अर्थस्य च मध्ये शक्त्यात्मकः सम्बन्धः वर्तते। अतः अस्माभिः ग्रामपदेन ग्रामः एव उच्यते। सा शक्तिः एका एव न तु नाना, ईश्वरेच्छायाः एकत्वात्। सा शक्तिः एका एव, नाना नास्ति। अत्र कदाचित् प्रश्नः भवति, एका एव शक्तिश्चेत् भिन्नभिन्नपदैः भिन्नभिन्नार्थाः कथं ज्ञातुं शक्यन्ते इति। सः अन्यः विषयः, तत्र केचन परिष्काराः मध्ये क्रियन्ते, ज्ञातुं शक्यते, तथापि क्लेशो नास्ति। एवञ्च आहत्य पदस्य अर्थस्य च मध्ये वर्तमानः सम्बन्धः शक्तिः इति मुख्यतया ज्ञातव्यम्। तत्र उदाहरणम् इदानीम् अस्माभिः प्रदर्शितम्। एवमेव अन्यदपि एकम् उदाहरणं, वृक्षपदात् वृक्षः बोद्धव्यः इति अस्ति। इदानीं वृक्ष इति एकं पदम्, अयम् अर्थः वर्तते। अनयोर्मध्ये वर्तमानः सम्बन्धः शक्तिः, अयं सम्बन्धः ईश्वरेच्छारूपः। तदेव उक्तमत्र। वृक्षपदात् वृक्षः बोद्धव्यः इति ईश्वरस्य इच्छायाः आकारः भवति। ईश्वरस्य इच्छा, एतादृशी इच्छा एव शक्तिपदेन उच्यते। सर्वत्रापि इदानीं ज्ञानम्, इदानीं मम ज्ञानं जातम् इत्युक्ते तत्र आकारः वक्तव्यः। मया घटः ज्ञातः इति कथनेन पर्याप्तं न भवति। ज्ञानस्य आकारः कः, कथं भवता ज्ञातम् इति अवगन्तुं शक्यते। तत् प्रष्टुं शक्यते। इदानीं कश्चन वदति, ओ मया घटः, भवता घटः ज्ञातो वा? मया घटः ज्ञातः। घटः ज्ञातो वा? तर्हि ज्ञानस्य आकारं वदतु। कथं कथं घटः ज्ञातः इत्याशयः। ज्ञानस्य आकारं वदतु, अयं घटः इति ज्ञातम्। एवं ज्ञानस्य आकारः भवति, इच्छायाः आकारः। सविषयकपदार्थानाम् आकारः वक्तव्यः। तर्हि इच्छायाः सविषयकत्वमस्ति। तर्हि ईश्वरस्य इच्छा वर्तते इत्युक्ते इच्छायाः आकारः कः? वृक्षपदात् वृक्षः बोद्धव्यः इति ईश्वरस्य इच्छा। वृक्षपदात् वृक्षः बोद्धव्यः इति इच्छायाः आकारः। एतादृश आकारीकी या इच्छा, सा इच्छा एव शक्तिपदेन कथ्यते इति। अतः अस्माभिः वृक्षपदेन वृक्षः एव ज्ञायते, न तु अन्यः इति ज्ञातम्। एतावता शक्तिविचारः संक्षेपेण दृष्टः। अयं विचारस्तु प्रागस्माभिः प्रमाणपरिचयवर्गेऽपि दृष्टः आसीत्, सैव विषयः पुनः पठितः। इदानीम् अत्र विशेषेण ज्ञातव्यमस्ति लक्षणाविचारः। शक्तिः ज्ञायते, का नाम लक्षणा इति लक्षणायाः विषये ज्ञातव्यमस्ति। पश्यामः। शक्यसम्बन्धो लक्षणा इति उक्तम्। तर्हि अत्र इतोपि एकः विषयः नूतनतया प्रविष्टः। शक्यः इति एकं पदं प्रविष्टं। लक्षणा नाम का? शक्यसम्बन्धः लक्षणा इत्युक्तम्। तर्हि अत्र शक्यः इति एकं पदं, शक्यपदं प्रविष्टं। शक्यं नाम किम्? तदुपपादयामि। शक्यं नाम
शक्ति विषयः शक्यः, शक्ति विषयः शक्यः। तत्र पश्यन्तु, वृक्षपदात् सः अर्थः बोद्धव्यः इति इच्छा आसीत् खलु भवतु, तर्हि अयम् अर्थः एव शक्यः इति उच्यते। पदेन शक्तिवृत्त्या यः अर्थः उपतिष्ठते सः अर्थः एव शक्यः इति पदेन कथ्यते। पुनरेकवारं वदामि, अत्र शक्तिः इति एका वृत्तिः खलु, शक्तिः इति एका वृत्तिः, तत्र संशयो नास्ति। तर्हि पश्यन्तु, वृक्षपदेन अयमर्थः उपतिष्ठते इत्युक्ते अस्माकं कृते ज्ञायते। वृक्ष इति पदं वदामश्चेत् अयम् अर्थः अस्माकं कृते ज्ञायते, पर्णादियुक्तः अयम् अर्थः अस्माकं कृते ज्ञायते। वृक्षपदात् अयम् अर्थः कथं ज्ञातः? शक्तिवृत्त्या ज्ञातः। सर्वदा वृत्त्या पदेन अर्थः उपस्थितः भवति, एवं व्यवहारः भवति। वृत्त्या पदेन अर्थः उपतिष्ठते। तर्हि वृक्षपदेन अयम् अर्थः कया वृत्त्या उपस्थितः? वृक्षपदेन अयम् अर्थः शक्तिवृत्त्या उपस्थितः। अग्रे यतोहि इदम् एवं किमर्थं वदन्नस्मि इत्युक्ते लक्षणया वृत्त्या अन्यः अर्थः उपतिष्ठति। इदानीं पश्यन्तु, वृक्षपदेन अयम् अर्थः कया वृत्त्या उपस्थितः? शक्तिवृत्त्या उपस्थितः। एवं वा? तर्हि किमपि पदम् उक्तं चेत् तत्र पदेन अर्थः उपतिष्ठते। उपस्थितिः नाम स्मरणम्, अनुभवात् अथवा स्मरणम् एव। उपस्थितिः नाम स्मरणम्। स्मरणविषयः उपस्थितः इति पदेन कथ्यते। तर्हि वृक्षपदेन अयमर्थः उपस्थितः शक्तिवृत्त्या। तर्हि पदेन शक्तिवृत्त्या यः अर्थः उपस्थितः सः अर्थः शक्यः इति पदेन कथ्यते। इदं सर्वे लिखित्वा स्थापयन्तु। पदेन शक्तिवृत्त्या यः अर्थः उपस्थितः सः अर्थः शक्यः इति पदेन कथ्यते। वृक्षपदेन शक्तिवृत्त्या अयम् अर्थः उपस्थितः इति कृत्वा अयम् अर्थः शक्यः इति पदेन कथ्यते। इदानीम् अत्र एकं स्वरूपं ज्ञातव्यम्। शक्तिः इति मध्ये वर्तते, शक्तिः इति मध्ये वर्तते। शक्तेः विषयः यः सः शक्यः। शक्तेः यः विषयः सः शक्यः। शक्तिविषयः नाम शक्तिवृत्त्या उपस्थितः अर्थः। शक्तिवृत्त्या उपस्थितः अर्थः एव शक्तिविषयः इति पदेन कथितः। तर्हि शक्तिविषयः यः सः शक्यः इति पदेन कथ्यते। तर्हि सा शक्तिः मध्ये वर्तते खलु। शक्तिनिरूपकं पदम्। लघुचित्ररूपेण प्रदर्शयामि, स्पष्टता भवति इति कृत्वा। पश्यन्तु, अत्र इदानीं शक्तिः इति वर्तते। पश्यन्तु, अत्र शक्तिः इति वर्तते इति चिन्तयन्तु। एवम् एकं चित्रं कृतवान्। एषा शक्तिः, ईश्वरेच्छारूपा शक्तिः। शक्तिविषयः अयं, शक्तेः विषयः अयम्, अतः अयं शक्यः इति पदेन कथ्यते। तर्हि शक्तिनिरूपकं भवति पदम्। शक्तिनिरूपकं भवति पदम्। तर्हि किं भवति? पदनिरूपिता या शक्तिः तादृशशक्तेः विषयः शक्यः। पुनः वदामि, स्पष्टता भवति। शक्तिः इत्यत्र मध्ये वर्तते। शक्तिः पदस्य अर्थस्य मध्ये वर्तमानः सम्बन्धः खलु। शक्तिः इत्युक्ते पदस्य अर्थस्य च मध्ये वर्तमानः सम्बन्धः। तर्हि एतादृशशक्तेः विषयः अयम्, अयं शक्यः। शक्तिनिरूपकं भवति इदं पदम्। एवञ्च यत् शक्तिनिरूपकं तदेव शक्तम् इति पदेन कथ्यते। शक्तिनिरूपकं शक्तम्, शक्तिविषयः शक्यः। बहु मुख्यमस्ति, एतादृश शब्दाः मुख्याः। शक्तिनिरूपकं शक्तं,
शक्तिविषयः शक्यः। तर्हि इतोपि सुलभेन कथयामि सम्बन्धं योजयित्वा। शक्तिः विषयतासम्बन्धेन अत्र अर्थे वर्तते। शक्तिः अर्थे अस्ति केन सम्बन्धेन? विषयतासम्बन्धेन अर्थे अस्ति, अतः शक्तिविषयः अर्थः। एवञ्च शक्तिः विषयतासम्बन्धेन यत्र सम्बद्धा सः भवति अर्थः शक्यः। शक्तिः निरूपकतासम्बन्धेन पदे सम्बद्धा। शक्तिः निरूपकतासम्बन्धेन पदे वर्तते, तथा कथयामः सौलभ्यार्थम्। शक्तिः निरूपकतासम्बन्धेन पदे अस्ति, एवञ्च निरूपकतासम्बन्धेन शक्तिमत् यत् पदं तदेव शक्तम् इति कथ्यते। तर्हि शक्तेः आश्रयः कः? सुलभं। शक्तिः नाम इच्छा, अतः शक्तेः आश्रयः भवति ईश्वरः, परमात्मा शक्तेः आश्रयः। तर्हि एतत् त्रयम् अत्र ज्ञातं। शक्तिः नाम इच्छा, शक्तिः समवायसम्बन्धेन ईश्वरे वर्तते, ईश्वरीय इच्छा सा इति कृत्वा। शक्तिः निरूपकतासम्बन्धेन पदे वर्तते, शक्तिः विषयतासम्बन्धेन अर्थे वर्तते। तदेव उक्तं शक्तिनिरूपकं पदं शक्तिविषयः अर्थः। शक्तिनिरूपकं यत् पदं तदेव शक्तं पदम् इति कथ्यते, शक्तम् इति पदेन कथ्यते। शक्तिविषयः अर्थः अयमर्थः शक्यः इति पदेन कथ्यते। शक्तिः विषयता आश्रयता सम्बन्धेन अथवा समवाय सम्बन्धेन ईश्वरे वर्तते इति एतत् त्रयम् अत्र मुख्यतया ज्ञातम्। एतत् त्रयं ज्ञातं चेत् सुलभं भवति अग्रिमविषयस्य निरूपणात्। अस्तु, तर्हि वयम् अग्रे गच्छामः। एतावत् ज्ञातम्। एकक्षणम्। तर्हि इदानीं शक्यः इति पदम् अत्र ज्ञातं। तादृशशक्यस्य यः सम्बन्धः स एव लक्षणः इति पदेन कथ्यते। पश्यन्तु अत्र पदम् अर्थः, पद अर्थयोर्मध्ये वर्तते शक्तिः, शक्तिविषयः शक्यः, एतावत् जातम्। इदानीं लक्ष्यः इति अग्रिमम्। शक्यस्य यो सम्बन्धः सः सम्बन्धः एव लक्षणः इति पदेन कथ्यते। शक्यस्य, शक्यः नाम पदेन शक्तिवृत्त्या उपस्थितः अर्थः शक्यः। पदेन शक्तिवृत्त्या उपस्थितः अर्थः शक्यः। तादृशशक्यस्य यो सम्बन्धः सः सम्बन्धः एव लक्षणः इति कथ्यते। शक्यस्य सम्बन्धः यः लक्षणः सा यत्र अस्ति तदेव लक्ष्यम् अथवा लक्ष्यः इति पदेन कथ्यते। शक्यस्य यो सम्बन्धः सः सम्बन्धः यत्र वर्तते सः पदार्थः लक्ष्यः इति पदेन कथ्यते। एकम् उदाहरणं दृष्ट्वा वयम् अत्र अवगच्छामः। उदाहरणम् उपपादयामि, सावधानतया सर्वे पश्यन्तु, शृण्वन्तु इति प्रार्थयामि। इदानीं पश्यन्तु, कश्चन उक्तवान् गंगायां घोषः अस्ति इति कश्चन उक्तवान्। गंगायां घोषः इति वाक्यम् अन्येन श्रुतम्। सः चिन्तयति गंगा शब्दस्य प्रवाहः इति अर्थः खलु। गंगा नाम कश्चन प्रवाहविशेषः, नदी खलु गंगा नाम। तर्हि प्रवाहः इति गंगा शब्दस्य अर्थः। घोष शब्दस्य ग्रामः इति अर्थः। अनेन किमुक्तं? गंगायां घोषः इत्युक्तम्।
गंगायाम इति उक्तत्वात् गंगा घोषस्य अधिकरणम् इति ज्ञायते। तर्हि गंगायाम घोषः नाम गंगारूप प्रवाहे घोषः अस्ति इति अवगम्यते। घोषः नाम ग्रामः। तर्हि कथं प्रवाहे ग्रामः भवितुमर्हति? प्रवाहे कश्चन ग्रामः अस्ति, प्रवाहे गच्छति सः ग्रामः, तर्हि प्रवाहे ग्रामः भवितुं नार्हति खलु। तर्हि यदा एतादृशः मुख्यः अर्थः अनुपपन्नः भवति तदानीं तत्र लक्षणा स्वीकर्तव्या। मुख्यमस्ति, पुनर्वदामि, यदा एतादृशः मुख्यः अर्थः तत्र अनुपपन्नः भवति तदानीं लक्षणा स्वीकर्तव्या भवति। पश्यन्तु, गंगा शब्दस्य प्रवाहः अर्थः। प्रवाहे घोषस्तु अनुपपन्नः एव। प्रवाहे घोषः कथं भवितुमर्हति? वक्तुः तात्पर्यमेव अनुपपन्नं भवति अत्र। यदा एतादृशः मुख्यः अर्थः अनुपपन्नः भवति तदानीम् अस्माभिः लक्षणा स्वीकर्तव्या भवति। इत्युक्ते गंगापदस्य पदेन शक्तिवृत्त्या उपस्थितः अर्थः प्रवाहः, तस्मिन् प्रवाहे घोषस्य अस्तित्वम् अनुपपन्नं भवति इति कृत्वा गंगा शब्दार्थः यः प्रवाहः, शक्यार्थः यः प्रवाहः, तस्य संबन्धः यत्र अस्ति तत् गंगा शब्दस्य अर्थः इति वदामि। गंगा प्रवाहः शक्यः वर्तते, प्रवाहस्य संबन्धः कुत्र अस्ति? तीरे वर्तते। प्रवाहस्य तीरे कः संबन्धः? संयोगाख्यः संबन्धः वर्तते। प्रवाहस्य तीरे कः संबन्धः वर्तते? संयोगाख्यः संबन्धः वर्तते। एवञ्च प्रवाहे घोषस्य स्थितिः अनुपपन्ना इति कृत्वा प्रवाहस्य प्रवाहे प्रवाहः संयोगसम्बन्धेन यत्र अस्ति तीरे वर्तते, तर्हि तत् तीरं गंगापदस्य अर्थः इति उच्यते। गंगापदस्य प्रवाहः अर्थो न, गंगापदस्य तीरम् अर्थः। गंगापदस्य प्रवाहः इति तु शक्तिवृत्त्या अर्थः। गंगापदेन शक्तिवृत्त्या उपस्थितः अर्थः प्रवाहः। गंगापदेन लक्षणया वृत्त्या उपस्थितः अर्थः तीरम्। पुनर्वदामि, गंगापदेन शक्तिवृत्त्या उपस्थितः अर्थः प्रवाहः, गंगापदेन लक्षणावृत्त्या उपस्थितः अर्थः तीरम्। कथं तीरं लक्षणावृत्त्या उपस्थितं? किमर्थम् अत्र लक्षणा स्वीकर्तव्या आपतिता? किमर्थं नाम गंगायां घोषः इति वाक्यं प्रयुक्तं। गंगायां घोषः इत्यनेन घोषस्य अधिकरणं गंगा इति ज्ञायते। घोषस्य अधिकरणत्वं गंगायाम् अनुपपन्नं। घोषस्य अधिकरणत्वं गंगायाम् अनुपपन्नं नाम वक्तुः तात्पर्यम् अत्र अनुपपन्नम् इति ज्ञायते। यदा एतादृश अनुपपत्तिः ज्ञायते तदानीं शक्यस्य यो सम्बन्धः सः यत्र अस्ति सः अर्थः पदस्य इति स्वीक्रियते। तर्हि प्रवाहस्य संयोगाख्यः सम्बन्धः तीरे वर्तते इति कृत्वा गंगापदस्य तीरम् अर्थः, गंगापदस्य तीरम् अर्थः। एवञ्च शक्यस्य यः सम्बन्धः, अयं सम्बन्धः एव लक्षणा इति पदेन कथ्यते। शक्यसम्बन्धः लक्षणः। तर्हि अत्र लक्षणायाः स्वरूपं किं? प्रवाह संयोगाख्यं लक्षणायाः स्वरूपं। संयोगाख्यं स्वरूपमस्ति लक्षणायाः। तत्र इच्छास्वरूपम् इत्यादिकं न भवति। अत्र इदानीं लक्षणायाः स्वरूपं भिन्नं भिन्नं भवति। संयोग एव भवेत् इति निर्बन्धः नास्ति। यतोहि शक्यस्य यः सम्बन्धः लक्ष्यार्थेन सः सम्बन्धः लक्षणापदेन कथ्यते। कदाचित् संयोगः, समवायः इति भिन्न भिन्नं भवितुमर्हति। तत्तस्थलानुरोधेन चिन्तनीयं। क्रमेण एतस्य भिन्न भिन्नानि उदाहरणानि आगच्छति, तदानीम् इतोपि स्पष्टता भवति लक्षणायाः विषये। तर्हि आहत्य शक्यसम्बन्धः लक्षण। शक्यः नाम
शक्तिवृत्त्या उपस्थितः अर्थः तस्य यो सम्बन्धः स एव लक्षणया वृत्त्या उपस्थितः अर्थः तीरम्। तर्हि गङ्गायां घोषः इत्यत्र तीरे घोषः इति अर्थः। गङ्गाशब्दस्य तीरम् इति अर्थः लब्धः। कथं? लक्षणया वृत्त्या तीरम् अर्थः। तर्हि गङ्गायां घोषः इत्यस्य तीरे घोषः इति अर्थः। एवञ्च लक्षणया वृत्त्यापि पदस्य अर्थः स्वीक्रियते। एवञ्च तीरे घोषः इति वाक्यार्थः लभ्यते। एषा लक्षणा त्रिविधा वर्तते। जहल्लक्षणा, अजहल्लक्षणा, जहदजहल्लक्षणा इति लक्षणायां त्रैविध्यम्। किं किं त्रैविध्यम्? एकं जहल्लक्षणा, अपरा वर्तते अजहल्लक्षणा, तृतीया वर्तते जहदजहल्लक्षणा इति। एवं लक्षणानां त्रैविध्यं वर्तते। तत्र प्रथमा वर्तते जहल्लक्षणा। जहल्लक्षणायाः विषये वयं पठामः। अत्र यदि प्रश्नाः सन्ति भवन्तः प्रष्टुमर्हन्ति। हस्तम् उपरि कुर्वन्तु, तदानीं प्रष्टुम्। अजित् महोदय वदन्तु। नमस्ते। नमस्ते नमस्ते वदन्तु। नमस्ते महोदय, श्रूयते वा इदानीं? श्रूयते, वदन्तु। मम प्रश्नः, इदानीम् अस्माभिः यत् गङ्गायाः तीरमेव विवक्षितमिति उक्तं, तत् तीरं नाम विवक्षितमर्थं, तस्य पुरतः यत् प्रवाहः भवति तत्तु तस्य वास्तविकमर्थम् अथवा डैरेक्ट् मीनिङ्ग्, अर्थात् यत् दृश्यते पुरतः तदेव तस्य अर्थः इति तदेव शक्यः। किन्तु यत् विवक्षितं तदेव लक्षणावृत्त्या ज्ञायते। तदेव लक्ष्यः। तात्पर्यं कुत्र अस्ति इति अस्माभिर्ज्ञातव्यम्। आम्, अवगतम्। दृष्ट्वा लक्षणं स्वीकर्तुं शक्यते अस्माभिः। आम्, यदि तत्र वक्तुः वाक्यं गङ्गायां मकराः एवमासीत् चेत्, गङ्गायां मकराः एवमासीत् चेत्, तर्हि तत्र विवक्षितमर्थं तु गङ्गायामेव अस्ति। गङ्गायाः तदानीं लक्षणा स्वीकर्तव्या नास्ति अस्माभिः। लक्षणावृत्तिः तत्र स्वीकर्तव्या नास्ति। स्वीकर्तव्या नास्ति इत्युक्ते लक्षणावृत्त्या अर्थोपस्थितिः सम्पादनीया नास्ति। शक्तिवृत्त्या अर्थोपस्थितिं सम्पाद्य अनन्तरं वयम् अन्वयं कुर्मः। ओ प्रवाहे मकराः सन्ति, गङ्गायां मीनः इति वा, गङ्गायां नौः इति वा किमपि भवितुमर्हति। तादृशस्तरे। आम् आम्, अवगतं महोदय, अवगतं। धन्यवादः। धन्यवादः। लक्ष्मीनारायण महोदय। नमस्ते महोदय। नमस्कारः, वदन्तु। शब्दज्ञानयोः मध्ये भेदः कः इति प्रश्नः अस्ति। यदि शब्दः उच्चारितः तदेव शब्दः इति उच्यते वा? सत्यं। स्वरूपं, शब्दस्वरूपं यत् इदानीं मया कथ्यमानः शब्दः भवतां कृते श्रूयमाणः अस्ति, तर्हि अत्र शब्दस्वरूपं वर्तते, उच्चार्यमाणः शब्दः। शब्दस्य उच्चारणं नास्ति, परन्तु मया ऊह्यते, अनुमीयते, तर्हि तत्र शब्दज्ञानम्। अथवा शब्दं वदन्ति भवन्तः, अहं शृणोमि, इदानीं यज्ञानम्, इदं शब्दज्ञानम्। यदि अनुच्चारितः शब्दः अस्ति मम मनसि, तद् शब्दज्ञानं वा? सत्यम्। अस्तु। अतः एक क्रीडा अस्ति डम् शैराड्स् इति, यत्र क्रीडायां एकपुरुषः चेष्टां करोति, अन्यः पुरुषः तत् किं वदति इति ऊह्यति, ऊहं करोति। तर्हि तत्र मनसि अन्यपुरुषस्य मनसि यः शब्दः आगच्छति तत् शब्दज्ञानमेव। सत्यं। तदनन्तरं सः तस्य उच्चारणं करोति, तदा तद् शब्दरूपेण आगच्छति, स्वरूपतां प्राप्यते। अस्तु,
धन्यवादः। धन्यवादः। योगात्मचैतन्य महोदय। योगात्मचैतन्य महोदय। नमस्कारः आचार्य। नमस्कारः। एवं। आचार्य श्रूयते वा? सम्यक् श्रूयते, वदन्तु। श्रूयते, वदन्तु। श्रूयते वा? अवश्यं श्रूयते, वदन्तु। एवम् एवम्। आचार्यः तत्र पदं न कारणं पदज्ञानं कारणं यतोहि तत्र चेष्टां दृष्ट्वा यः शाब्दबोधः जायते तस्य अनुपपत्तिः स्यात् अथवा तत्र व्यतिरेकव्यभिचारः स्यात् इति उक्तं। किन्तु चेष्टां दृष्ट्वा तत्र साक्षात् अनुमानेनैव नाम तत्र अनुमितिः एव भवति खलु। शाब्दज्ञानं कथं तत्र भवति नाम अनुमानेन सह शब्दं जानाति एवं तस्य शाब्दज्ञानं भवति इत्यत्र किं प्रमाणमस्ति? पश्यन्तु, वस्तुतः तत्र सः किं वदति इति वयं प्रथमतया चिन्तयामः। तत्र स्थितिः तथा भवति, सः एक्शन् करोति। यदि इदानीम् एवं समीचीनं, भवद्भिः उक्तं सम्यक् अस्ति। तत्र किञ्चित् स्तरः ज्ञातव्यः। इदानीं कश्चन वाक्शक्तिरहितः वर्तते चिन्तयामः, कश्चन पुरुषः तादृशः अस्ति। अस्माकं पुरतः स्थित्वा सः अभिनयं करोति, एवं करोति, एवं किमपि एकम् अभिनयं करोति। तर्हि वयं तादृश अभिनय दर्शनमात्रेण न अवगच्छामः प्रथमतया। यदा वयं पश्यामः ततः तत्र एतादृश अभिनयस्य एतादृश अभिनयस्य अयम् अभिप्रायः इति द्योतयितुं सः इतोपि भिन्न भिन्न परिकरान् उपयुज्य प्रदर्शयति इति चिन्तयामः। तदानीम् अवगच्छामः, ओ एतादृश अभिनयस्य अयमर्थः इति जानीमः। इत्युक्ते एतादृश अभिनयेन एनं शब्दं वक्तुम् इच्छति सः इति तदानीं वयं ज्ञातवन्तः। तर्हि अभिनयं कृतवान्, अभिनयेन शब्दं ज्ञातवान्, शब्दं ज्ञात्वा अनन्तरं बोधं प्राप्तवान् इति एकः स्तरः। परेद्यपि किं जातं, सः अभिनयं कृतवान्, अभिनयमात्रेण मया ज्ञानं सम्पादितम्। अत्र इदानीम् अनुमानं वर्तते। प्रथमस्तरे यदा शब्दः ज्ञातव्यः अस्ति, ततः परं शाब्दबोधः सम्पादनीयः अस्ति। द्वितीयस्तरे इत्युक्ते श्वः परश्वः परपरश्वः यदा यदा सः मत्पुरतः इतः परं तादृशम् अभिनयं प्रदर्शयति, अभिनयमात्रेण अर्थम् अहं झटिति ज्ञातुं शक्नोमि। इदानीम् अस्मिन् स्तरे मया शब्दः अनुमातव्यः नास्ति, साक्षात् अर्थं गृह्णामि। तर्हि अत्र अनुमितिः वर्तते। एवमस्ति वा? एतादृश चेष्टा, एतादृशार्थज्ञापकः साक्षात् अहम् अनुमितिं प्राप्नोमि। पुनः तत्र शब्दः चिन्तनीयः इति किमपि नास्ति मम। प्रथमतया मया यदा चेष्टा दृश्यते तर्हि मया तदा शब्दः चिन्तनीयः, ततः परं मया शाब्दबोधः सम्पाद्यते। अथवा कदाचित् कश्चन चेष्टां दृष्ट्वा प्रतिपर्यायं शब्दं विचिन्त्यैव शाब्दबोधं प्राप्नुयात्, तस्य अधीनं तत्। द्वितीयवारमपि अहं चेष्टां श्रुत्वा ओ आगच्छतु इत्यभिप्रायः इति पदम् अत्र अनुमाय, ततः एतादृशचेष्टा, एतादृश किं पदबोधकः इति पदम् अनुमाय ततः परं तेन पदेन शाब्दबोधं प्राप्नुयात्। तदपि अग्रिमदिनेषु भवितुमर्हति कदाचित्, तस्य अधीनं। कदाचित् चेष्टया साक्षात् अनुमितिं प्राप्नुयात्। अत्र तात्पर्यं किम् अस्माकं, यत्र तु चेष्टया शब्दम् अनुमाय ततः परं शाब्दबोधं प्राप्नोति, तत्र पदं नास्ति, पदज्ञानमेव अस्ति इति कृत्वा पदज्ञानस्यैव करणत्वं वक्तव्यम् इत्यत्र दातव्यम्। एवम् अवगतम्? एवम् अवगतम् आचार्य, अवगतम्। इतोपि एकः प्रश्नः। तत्र इच्छा, ईश्वरेच्छा शक्तिः, सा शक्तिः नाम तस्याः शक्तेः विषयः यः सः शक्यः इति उक्तं, किन्तु शक्तेः विषयः पदमपि भवितुम् अर्हति खलु? नास्ति, पदं विषयः नास्ति वा? बहु सम्यक् गृहीतमस्ति, क्लेशो नास्ति। तत्र तु विशेष्यता सम्बन्धेन इति मया वक्तव्यं। भवद्भिः समीचीनं स्थलं प्रदर्शितम्।
इच्छायां पदमपि विषयः यतोहि अनेन पदेन अयमर्थः बोद्धव्यः इत्येव इच्छा यः वर्तते। इच्छायां यद्यपि पदं विषयः तथापि विशेष्य विधया यः विषयः स एव शक्यः। तर्हि विशेष्यविधयः एवं तत्र पदं प्रकारविधया वर्तते, अनन्तरम् अर्थः विशेष्यविधः। अहम् अग्रिमकक्षायां तत् प्रदर्शयितुं शक्नोमि। प्रकारविधेयभावं प्रकारविशेष्यभावं प्रदर्शयितुं शक्नोमि। तत्र आकारः वर्तते खलु, अस्मात् पदात् अयमर्थो बोद्धव्यः इति। तत्र पदं प्रकारविधया भासते, अर्थः विशेष्यविधया भासते। तर्हि शक्तिः विषयतासम्बन्धेन इत्यत्र किञ्चित् परिष्कृत्य वदामि। शक्तिः विशेष्यतासम्बन्धेन यत्र अस्ति स एव शक्यः। पदे शक्तिः वर्तते प्रकारतासम्बन्धेन इति वदामः। प्रकारतासम्बन्धेन एवमेवं प्रकारविधया तर्हि पदं किं वक्तव्यं भासते, शक्तिः एवं विशेष्यतासम्बन्धेन यत्र शक्तिः विशेष्यतासम्बन्धेन यत्र अस्ति सः शक्यः, एवं समीचीनं। प्रकारताख्यविषयतासम्बन्धेन यत्र अस्ति सः तत्पदम् इति। इति मास्तु, यतोहि प्रकारविधे तत्र बहवः अंशाः भासन्ते। शक्तं नाम किं नाम ओहो शक्तिनिरूपकं पदं। शक्तिनिरूपकम् शक्तिः निरूपकतासम्बन्धेन पदे अस्ति, नाम पदनिरूपिता शक्तिः भवति सर्वदा। शक्तिनिरूपकं पदं चेत् पदनिरूपिता शक्तिः, अधस्तादुपरि गच्छति। शक्तिनिरूपकं पदं पदनिरूपिता शक्तिः, शक्तिविशेष्यः अर्थः शक्यः। एवम् अवगतम्? तत्र अत्रापि एकं शक्तिनिरूपकं पदं, किन्तु पदे अपि शक्तिः वर्तते। तर्हि शक्यनिरूपिका शक्तिः अपि भवति खलु? शक्यनिरूपिका शक्तिः भवति वा पदे अपि शक्ति एवमेवं पदे शक्तिः अस्ति इति कृत्वा तर्हि एवं वदामः। शक्यः इदानीम् उक्तरीत्या शक्तिः विषयी, शक्यः विषयः इति कृत्वा शक्तिनिष्ठविषयिता निरूपितविषयता पदे अस्ति इति कृत्वा पदनिरूपितापि शक्तिः भवितुमर्हति इति भवद्भिरुक्तम्। तथैव शक्तिनिरूपकत्वम् अर्थे क्षम्यताम्, अर्थे शक्तिनिष्ठविषयिता निरूपित विषयताश्रयः अर्थः। तस्मात् शक्ति निरूपकः अर्थः न भवति, शक्तिनिष्ठविषयिता निरूपकः भवति अर्थः। शक्तिनिष्ठविषयिता निरूपकः भवति अर्थः। शक्तिनिष्ठा विषयिता, शक्तिः विषयी भवति, शक्तिनिष्ठविषयिता निरूपकः भवति अर्थः एवं। परन्तु ईश्वरवृत्तिः या शक्तिः, तादृशशक्ति साक्षात् निरूपकं भवति पदमेव इति विशेषः। अतः पदनिरूपितत्वमेव शक्तौ अस्ति। अवगतम्? एवम् अस्तु, एवम्। धन्यवादः। धन्यवादः। श्रीनिवासन् महोदयः। नमो नमः आचार्यः। यादृशे चेष्टया यद् अर्थं गृह्यते तद् अनुमानेन गृह्यते इति भवान् उक्तवान्। तादृशं यदि वयं लक्षणार्थं यदि पश्यामः चेत् तत्र अपि अनुमानेन गृह्यते इति उक्त्वा समीचीनं भवति वा? इत्युक्ते इदानीं गङ्गापदेन स्थिररूपः अर्थः अनुमानेन गृह्णामि इति वा? इत्येव। गङ्गापदस्य तीरम् अर्थः, तीरं मया अनुमीयते इति तु अनन्तरं चेत् भवितुमर्हति। प्रथमतया अनुपपत्तिः चिन्तनीया। तत्र यथा उत्तरमुक्तं तद्वदेव अत्रापि वक्तव्यं भवति। इदं प्रथमतया साक्षात् न ज्ञायते, आदौ एव न ज्ञायते। इदम् अनुपपत्तिः ज्ञातव्या, ज्ञात्वा
ततः परं लक्षणया वृत्त्या तीरं ज्ञातव्यं तदानीं गङ्गायाम् इत्यत्र किं गङ्गाशब्दस्य तीरमर्थः इति ज्ञातं लक्षणया वृत्त्या तीरः उपस्थितः क्लेशो नास्ति तर्हि एषा लक्षणा इति जातम् इतः परं गङ्गायां घोषः इति यदा यदा वाक्यम् उच्यते साक्षात् गङ्गापदेन तीरमेव उपदिष्टम् इतः परं तत्र अनुपपत्यादिकं चिन्तनीयं नास्ति तर्हि प्रथमतया लक्षणया वृत्त्या अर्थोपस्थितिर्वक्तव्या तत्रापि एवं वदन्ति महोदयाः एवं वदन्ति निरूढलक्षणा स्वारसिकलक्षणा इति लक्षणायां द्वैविध्यं वदन्ति विशेषेण निरूढलक्षणा नाम अनादितात्पर्यवती लक्षणा इत्युक्ते गङ्गायां घोषः इत्यत्र अनादितात्पर्येण गङ्गाशब्दस्य अनादिकालात् गङ्गाशब्दस्य तीरे एव लक्षणा स्वीकृता तर्हि निरूढलक्षणा नाम पदश्रवणानन्तरं झट् इति तीरमेव उपतिष्ठते अतः निरूढलक्षणा इति वदन्ति स्वारसिकलक्षणा इत्युक्ते पदश्रवणानन्तरम् अनन्तरं वयं तत्र तात्पर्यानुपपत्तिं सर्वं ज्ञात्वा ततः परम् अयमर्थः इति जानीमः तत्र स्वारसिकलक्षणा इति भेदं वदन्ति अतः अनुमानमपि नापेक्षितं साक्षात् लक्षणया वृत्त्यैव उपतिष्ठति निरूढलक्षणया गङ्गायां घोषः इत्यत्र गङ्गापदश्रवणानन्तरं झटिति तीरम् उपतिष्ठति ओके सम्यक् एव अवगतम् महोदय धन्यवादः धन्यवादः सत्यमहोदयाः प्रश्नः अस्ति नमस्ते महोदय नमस्ते अत्र कृत्प्रत्ययः तद्धितप्रत्ययः ये सर्वे नैयायिकाः स्वीकरोति वा अवश्यं गीता मते अस्ति वा अस्ति अस्ति तर्हि यत् पदमस्ति घटः इति घट प्रातिपदिकमस्ति तदपि वाक्यं भवति वा तेषां मते किमर्थम् इत्युक्ते घट् इति धातु स्वीकृत्य तद् किमपि कृत्प्रत्ययः येन घट इति भवति इदानीं घट इति धातोः कः अर्थः पश्यामः घट इति धातोः कश्चन अर्थः वर्तते चेत् घट इति धातोः वर्तते कश्चन अर्थः वर्तते अस्तु कः इति वयम् अग्रे पश्यामः कश्चन अर्थः वर्तते स्वीकुर्मः वर्तते एव घट इति धातोः कश्चन अर्थः तर्हि तादृशार्थे घट इति धातुस्तु शक्तः एव अस्ति शक्तमेव अस्ति चिन्ता नास्ति इदानीं घट इति पदेन शब्देन कश्चन अर्थः उपतिष्ठते चेत् शक्तिवृत्त्या तर्हि घट इत्यस्य शक्तत्वम् आगतम् मृण्मयपात्र चेष्टारूपार्थः समीचीनं मृण्मयपात्रं तावत् पात्ररूपार्थः केवलं घट इति पदेन नोपतिष्ठते तर्हि घट इति प्रातिपदिकेनैव मृण्मयपात्ररूपः अर्थः उपदिश्यते तर्हि मृण्मयपात्ररूप अर्थः घट इति पदेन शक्तिवृत्त्या उपतिष्ठते तर्हि मृण्मयपात्र विषयी या शक्तिः तादृशशक्तिनिरूपकं भवति घट इति पदमेव घट इति एव पदं न तु घट इति पदं तर्हि मृण्मयपात्रे शक्तं पदं घट इति पदं चेष्टायां शक्तं पदं घट इति पदं मृण्मयपात्रे शक्तं पदं घट इति पदम् एवं रूपेण विभज्य ज्ञातव्यम् तत्र कृत्प्रत्ययः अपि अस्ति तस्य अपि स्वीकरणीयं घट इदानीं चिन्तनीयं भवति तादृशकृत्प्रत्ययार्थः कश्चन यदि स्यात् प्रत्ययेनापि कश्चन अर्थः उपतिष्ठते उपस्थाप्यते शक्तिवृत्त्या वा लक्षणया वृत्त्या वा तर्हि घट इत्यस्य वाक्यत्वे विरोधो नास्ति स्वीकर्तुं शक्यते कः अर्थः इत्येव चिन्तनीयं तावदेव तद्वदेव रक्षति इति धातोः रूपमस्ति रक्षति इति रूपं तत्र रक्ष गणविकरणमपि अस्ति शप् विकरणं तर्हि रक्ष अकार ति प्रत्यय त्रयमपि अस्ति तत्र अकारमपि शप् प्रत्यय अपि पदं तत्र शप् प्रत्ययस्य कोऽपि अर्थः अस्ति वा अथवा रक्ष इति धातोः रक्षणरूपार्थद्योतकत्वमात्रं वा इदं सर्वं चिन्तनीयं यदि शप् इति विकरणस्य पृथक् अर्थः कश्चन वर्तते तर्हि
तस्यापि तदानीमेव तस्यापि शक्तत्वम् आगतं, तदानीं तस्यापि पदत्वम् आगच्छति, तदानीं तद् सहितस्य रक्षधातोः वाक्यत्वम् आगच्छति। यदि शप् प्रत्ययस्य कोऽपि अर्थः नास्ति, सः केवलं तत्र द्योतकत्वेन उपस्थितः, तर्हि तत्सहितं चेदपि तत् वाक्यं न भवति, पदमित्येव वक्तव्यम्। पृथक् अर्थः अस्ति चेदेव तस्य शक्तत्वं, तदानीमेव तस्य पदत्वं। तेन कश्चन अर्थः शक्तिवृत्त्या वा लक्षणीयवृत्त्या वा उपतिष्ठते, तर्हि तस्य शक्तत्वं वा लाक्षणिकत्वं वा आगच्छति, तदानीमेव तस्य पदत्वं वक्तव्यम्। अस्तु, धन्यवादः। वंशीसुधा भगिनी। नमस्कारः महोदय। प्रश्नद्वयम् अस्ति। प्रथमः प्रश्नः अस्ति, तत्र कुत्रापि पश्यामि गङ्गायाः कोशः एव उदाहरणं दास्यन्ति, तत्र अन्यत् उदाहरणं किमपि अस्ति वा अवगमनार्थम्? न, अवश्यं दास्यामि, अग्रिमकक्षासु दास्यामि। अस्तु। द्वितीयः प्रश्नः अस्ति, पूर्वस्यां कक्षायाम् अस्ति, पृच्छामि वा अधुना? अस्तु। प्रागभावप्रतियोगित्वं कार्यलक्षणं शाब्दबोधे अन्वयति इति उक्तं, तत्र प्रागभावप्रतियोगित्वं कार्यलक्षणं कथम् अन्वयति, तत् न अवबुद्धं मया। वदामि। इदानीं शाब्दबोधः उत्पद्यते इति स्थितिः। शाब्दबोधः उत्पद्यते खलु शब्दप्रमाणेन? सत्यम्। उत्पत्तेः प्रागभावः आसीत् वा न शाब्दबोधस्य? समीचीनं, आसीत् खलु? तर्हि शाब्दबोध प्रागभावस्य प्रतियोगी कः? शब्दः एव। शाब्दबोधः। यस्य प्रागभावः उच्यते सः शाब्दबोधस्य प्रागभावस्य प्रतियोगी शाब्दबोधः अस्ति। शाब्दबोधः। तर्हि प्रागभाव प्रतियोगित्वं शाब्दबोधे आगतं। सत्यं। तर्हि यद् यद् उत्पद्यते तत्र सर्वत्रापि प्रागभाव प्रतियोगित्वम् आगच्छति। शाब्दबोधोऽपि उत्पद्यते इति कृत्वा शाब्दबोधप्रतियोगित्वं प्रागभाव प्रतियोगित्वं तत्र आगच्छति। यद्यद् उत्पद्यते तत्र सर्वत्रापि प्रागभाव प्रतियोगित्वम् अस्ति चेत् शाब्दबोधोऽपि उत्पद्यते, तर्हि प्रागभाव प्रतियोगित्वं शाब्दबोधेऽपि अस्ति, समन्वयः जातः। एवम्। अस्तु अस्तु, अवगतं महोदय, धन्यवादः महोदय। अपि च तत्र शक्तिः लक्षण तत्र कथं स्वीकरणीयमस्ति, यतोहि तत्र डैरेक्ट् मीनिङ्ग् यत् अस्ति तत् शक्तिः अस्ति, तत् लक्षणा तु इण्डैरेक्ट् मीनिङ्ग् अस्ति। यदा तत्र डैरेक्ट् मीनिङ्ग् न अवबुध्यते तर्हि तत्र इण्डैरेक्ट् मीनिङ्ग् स्वीकुर्मः, तर्हि तत्र कुत्र कुत्र एवं यदि अहं वदामि तत्र गङ्गायां निश्चयेन अत्र घोषः अस्ति, अधुना तु अस्ति, बहुत्र स्थलेषु गङ्गायां घोषः अस्ति इति। प्रवाहे घोषः अस्ति वा? प्रवाहे तु नास्ति। अस्तु, तत्र नद्यां कोशः भवितुम् अर्हति, परन्तु प्रवाहे तु नास्ति। अस्तु। गङ्गा शब्दस्य नदी इत्येव अर्थः। एवम्। अस्तु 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 अस्तु, धन्यवादः महोदय, अवगतं, धन्यवादः। रवि महोदयः। नमस्ते आचार्य। श्रीनिवास महोदयस्य प्रश्नस्य उपरि चिन्तनं नाम तत्र लक्षण अपेक्षया अनुमानेनैव ज्ञातुं शक्यते खलु इति तेषां प्रश्नः आसीत्। परन्तु तथा चेत् यत्र यत्र गङ्गा शब्दोच्चारः तत्र तत्र तीरार्थः इति व्याप्तिः वक्तुं न शक्यते खलु, न यतोहि गङ्गा जले व्यभिचारः भवति खलु। सत्यं, समीचीनं, भवद्भिः उक्तम्। अतः इदमपि एषापि युक्तिः वक्तुं शक्यते। अत एव प्रायः अत्र निरूढलक्षणा वक्तव्या इति सर्वैः शास्त्रकारैः उच्यते। निरूढलक्षणं नाम पदश्रवणानन्तरं यदि झटिति रक्ष्यार्थः एव अस्माकं कृते बुद्धः भवति, तर्हि तादृशे अर्थे तस्य पदस्य निरूढलक्षणा इति वदन्ति। तावदेव। सौमेन् महोदयः। नमांसि आचार्याः। भवतां नाम किं? नमांसि। सौमेन इति। सौमेन। अस्तु, वदन्तु। पूर्वं ये प्रश्नाः कृतवन्तः तत्रैव वदामि, व्याप्तिः तथा निरूढलक्षणयोः मध्ये सम्बन्धः अस्ति वा? यतोहि व्याप्तिस्थले धूमश्रवणादेव अग्नेः स्मरणं भवति, तद्वत् निरूढलक्षणास्थले गङ्गापदश्रवणादेव गङ्गातीरस्य स्मरणं भवति।
तत्र साम्यम् अस्ति वा किमपि इत्येव प्रश्नः। व्याप्तिः प्रत्यक्षाश्रिता भवति, प्रत्यक्षम् उपजीव्य भवति व्याप्तिः कदाचित्। परार्थानुमाने तु तथा वक्तव्यमिति नास्ति। अस्तु, निरूढलक्षणास्थले तावत् इदानीं किमस्ति, गङ्गायां घोषः इति मया वाक्यम् उक्तं, तर्हि केनचित् वाक्यमुक्तं तत्र मया अन्येन उक्तम् अवगतं, भोः अत्र गङ्गाशब्देन तीरमेव गृहीतव्यं, तीरे एव इदं लक्षणा वर्तते इति तु श्रुत्वा मया अवगतं। तर्हि अत्र गङ्गापदं श्रुत्वा झटिति तीरमेव ज्ञातम्। अत्र मया व्याप्तिः इत्यादिकं किमपि नैव चिन्तितमस्ति, भवद्भिः उक्तरीत्या विभिचरितमेव भवति पुनः, यतोहि गङ्गाशब्दस्य प्रवाहरूपार्थोऽपि अस्ति इति कृत्वा। तर्हि साम्यं किं, वैषम्यं किं, कः भेदः? व्याप्तिः प्रत्यक्षम् उपजीव्य गच्छति, अत्र तु प्रत्यक्षम् उपजीव्य गन्तव्यमिति नास्ति इति विशेषः वक्तुं शक्यते। आम्, बुद्धं बुद्धं। समीचीनं। शैलजा भगिनी। तेषां सम्पर्कः अत्र समापयामः, अग्रिमपाठे पुनर्मिलामः श्वः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः, गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। नमः कणादगौतमादिभ्यस्तर्कविद्यासम्प्रदायकर्तृभ्यो ऋषिभ्यो महद्भ्यो गुरुभ्यः प्रणामः। श्वः मिलामः। धन्यवादः महोदय। धन्यवादः।